गणेशाय नमः अथ स्तोत्र नारदौ उवाच प्रणम्य शिरसा देवम् गौरीपुत्रम् विनायकम् भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डञ्च एकदन्तं द्वितीयकम् तृतीयं कृष्णबिङ्गाक्षम् गजवक्रं चतुर्थकम् लम्बोदरं पञ्चमञ्च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टकम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्य यः पठेन्नरः न च विघ्नभयम् तस्य सर्वसिद्धिकरं प्रभो विद्यार्थि लभते विद्याम् धनार्थि लभते धनम् पुत्रार्थि लभते पुत्राम् मोक्षार्थी लभते गतिम् जपेद् गणपतिस्तोत्रं स्तोत्रम् षड्भिर्मासै फलम् लभेत् संवत्सरेण सिद्धिञ्च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कटनाशनम् नाम श्रीगणेशस्तोत्रम् सम्पूर्णम्